वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालां प्रति स्वागतं व्याहरामि। मम नाम रेमिल्ल वेंकटरामकृष्णशास्त्री। अहं हैदराबाद विश्वविद्यालये आचार्यत्वेन कार्यं करोमि। अद्य पंचमपत्रे लघुशब्देन्दुशेखरे विसर्गसन्धौ विसर्गस्य सत्वविधानम् एवं विसर्गस्य विसर्गविधानं च अधिकृत्य पाठयामि। अस्मिन् पाठे विसर्गस्य सत्वविधिः उच्यते। तत्र विसर्जनीयस्य सः नमस्परसोर्गच्योः तिरसोऽन्यतरस्याम् अतः कुरु कमि कंस कुंभपात्र कुशाकर्णेषु अन्वयस्य इत्यादिभिः सूत्रैः तत्र विसर्गस्य सत्वं विहितम्। एवं विसर्गस्य वाशरी शिर्पूर्वाह्यः इत्यादिभिः सूत्रैः विसर्गस्य विसर्ग एव विहितः। एतदंशाः अस्मिन् पाठे मुख्यतया बोध्यन्ते। तत्र आदौ विसर्गस्य सत्वविधाने सोपदादौ इति सूत्रम् आदिमम्। सः अपदादौ इति पदच्छेदः। विसर्जनीयस्य सः इत्यतः विसर्जनीयस्य इत्यनुवर्तते। कुप्वोः कप्वौ च इत्यतः कुप्वोः इत्यनुवर्तते। अपदादौ इति तद्विशेषणम्। अपदादौ इति सूत्रे सौत्रत्वात् एकवचनम्। एवञ्च विसर्जनीयस्य सः स्यात् अपदाद्योः कुप्वोः परयोः इत्यर्थः। सूत्रे सोपदादौ इत्यत्र अपदादौ इति एकवचनं वर्तते। तत् सौत्रत्वात् एकवचनम् इत्युक्तं, परन्तु कुप्वोः इति द्विवचनसत्वात् एतदपि द्विवचनान्ततया विपरिणम्यते। अतः अपदाद्योः कुप्वोः परयोः इत्यर्थः उच्यते। तत्र कुप्वोः कवर्गपवर्गयोः इत्युक्तौ कस्य कवर्गपवर्गयोः इत्याकाङ्क्षायां पाशकल्पकाम्येष्विति वाच्यम् इति वार्तिकात् पाश कल्प का काम्य एतेषां प्रत्ययानां कुप्वोः परयोः इत्यर्थः स्वीकर्तव्यः। एवञ्च पाशकल्पकाम्य प्रत्ययावयवयोः कुप्वोः परयोः विसर्गस्य सः स्यात् इति सूत्रार्थः फलति। अत्र उदाहरणं पयस्पाशं। पयस् शब्दात् पाशप् प्रत्यये पयस् पाशा इति स्थिते सस्य ससशिशोरुः इति सूत्रेण ऋत्वे रेफस्य करवसानयोर्विसर्जनीयः इत्यनेन विसर्गे पयः पाशम् इति स्थिते अनेन सूत्रेण विसर्गस्य सत्वे पयस्पाशम् इति रूपं भवति। एवमेव यशस्कल्पं। यशस् शब्दात् कल्पपु प्रत्यये यशस् कल्प इति स्थिते सकारस्य ससशिशोरुः इति सूत्रेण ऋत्वे रेफस्य खरवसानयोर्विसर्जनीयः इति सूत्रेण विसर्गे तस्य विसर्गस्य अनेन सूत्रेण कल्पप्रत्यय परकत्वात् सत्वादेशे यशस्कल्पम् इति रूपं भवति। अनव्ययस्येति वाच्यम्। अन्यत् वार्तिकमेतत् न अव्ययस्य अनव्ययस्य। नाम अव्ययसम्बन्धिनः विसर्गस्य सत्वं न भवति। अत्र प्रसज्यप्रतिषेधः स्वीक्रियते। अतः अव्ययस्य न भवति इति अनव्ययस्य। अतः अव्ययसम्बन्धिनः विसर्गस्य सत्वं न भवति इति वार्तिकस्य फलितार्थः। प्रातः कल्पम्। अत्र प्रातर् इति रेफान्तमव्ययम्। अत्र अव्ययसम्बन्धिनः रेफस्य विसर्गे शसि तस्य विसर्गस्य अनेन सूत्रेण सत्वं न भवति
అనవ్యయస్య ఇది వార్తికాత్. అవ్యయం చ అవ్యయీభావాతిరిక్త అవ్యయమేవ గృహ్యతే వ్యాఖ్యానాత్. అత్ర వార్తికే అనవ్యయస్య ఇత్యస్మిన్ అవ్యయపదం వర్తతే. తచ్చ అవ్యయం అవ్యయీభావసమాసాతిరిక్తమేవ అవ్యయం గృహ్యతే. అవ్యయీభావశ్చ ఇత్యనేన అవ్యయీభావసమాసస్యాపి అవ్యయసంజ్ఞా వర్తతే. అతః అత్రత్య అవ్యయశబ్దేన కేవలం అవ్యయం గృహ్యతే నతు అవ్యయీభావసమాసః గృహ్యతే వ్యాఖ్యానాత్. ఏవం వ్యాఖ్యానేన ఉపపయస్కామ్యతి ఇత్యాదౌ సత్వసిద్ధిః ఏతచ్చ అవ్యయీభావశ్చ ఇత్యత్ర భాష్యే స్పష్టం. అన్యత్ వార్తికం కామ్యే రోరేవేతి వాచ్యం ఇది వార్తికం. అత్ర గీః కామ్యతి ఇత్యుదాహరణం. గ్రూ నిగరణే ఇత్యస్మాత్ ధాతోః క్విప్రచయే గీర్ శబ్దः నిష్పన్నः భవతి. అత్ర గ్రూధాతోః రోతయిద్ధాతోః ఇత్యనేన ఇత్వేతస్య రపరత్వే గిర్ इति भवति. र्वोरुपधाया दीर्घैकः इत्यनेन उपधायाः इकारस्य दीर्घे गीर् भवति. अत्र विद्यमान रेफः रुः न भवति, केवलं रेफः एव भवति. तस्य स्थाने विसर्गे तादृशविसर्गस्य सत्वं न भवति. कुत इति चेत् अनेन वार्तिकेन काम्ये रोरेवेति वाच्यम इत्युक्तत्वात् रोह एव नाम रुस्थानिक विसर्गस्यैव काम्ये परे सत्वं भवति. अत्र तु गीः काम्यति इत्यत्र विसर्गः रेफस्थानिकः न तु ऋत्वस्थानिकः, अतः अत्र सत्वं न भवति. एवमेव वाः काम्यति इत्यत्रापि न भवति. तत्र वार् वारि शब्दार्थकः पर्याय शब्दः वार् शब्दः. अत्र रेफस्य विसर्गे वाह काम्यति इति वर्तते. अत्रापि विसर्गस्य रुस्थानिकत्वाभावात् सत्वं न भवति. अनन्तरं सूत्रं नमस्पुरसोर्गत्योः. नमस्पुरसोः गत्योः इति पदच्छेदः. सोपदादौ इत्यतः सः इत्यनुवर्तते. विसर्जनीयस्य सः इत्यतः विसर्जनीयस्य इत्यनुवर्तते. कुप्वोः कप्वौ च इत्यतः कुप्वोः इत्यनुवर्तते. गतिसंज्ञयोः अनयोः विसर्गस्य सः स्यात् कुप्वोः परयोः इति सूत्रार्थः फलति. इतः परम् अपदादौ इति न सम्बध्यते व्याख्यानात्. नारायणं नमस्कृत्य इत्यादि लक्ष्यमूलकात् व्याख्यानात् इत्यर्थः. नाम तत्र अपदादौ पूर्वसूत्रे सोपदादौ इति वर्तते. तत्रत्यम् अपदादौ इति पदम् इतः परं न सम्बध्यते. अत एव नारायणं नमस्कृत्य इत्यादि संगच्छते. अतः व्याख्यानात् नाम लक्ष्यमूलकात् व्याख्यानात् प्रयोगशरणं व्याकरणम् इत्युक्तत्वात् तादृश लक्ष्यं स्वीकृत्य तदनुरोधेन अत्र व्याख्यानं कृतं. देवान् नमस्करोति इति भाष्योदाहरणमपि अत्र प्रमाणं. नाम नमस्करोति अत्र विसर्गस्य सकारः आदेशः दृश्यते. अपदादौ इति यदि सम्बध्यते तदानीं नमस्करोति इति उदाहरणम् असङ्गतं स्यात्. अतः अपदादौ इत्येतत् पदम् इतः परं न सम्बध्यते इति व्याख्यानं कृतम्. उदाहरणमत्र
నమః కరోతి ఇతి స్థితే సాక్షాత్ ప్రభృతిత్వాత్ క్రియో యోగే విభాషయా గతిసంజ్ఞాయాః సత్వాత్ విసర్గస్య అనేన సత్వే నమస్కరోతి ఇతి రూపం. గతిసంజ్ఞాభావపక్షే నమః కరోతి ఇతి రూపం. ఏవం పురః కరోతి ఇతి స్థితే పురోవ్యయం ఇతి నిత్యం గతిసంజ్ఞాయాం అనేన సత్వే పురస్కరోతి ఇతి రూపం. అనవ్యయస్య పురుషబ్ద బహువచన సంబంధినః పురః ఇత్యత్ర విసర్గస్య అగతిత్వాత్ న సత్వం పురః ప్రవేష్టవ్యాః ఇత్యేవ. తత్ర పురస్ इति अव्ययं वर्तते. एवं पुरुषशब्दात् बहुवचने पुरस् इति वर्तते. अत्र अव्ययस्यैव पुरस् इत्यस्य पुरोव्ययम् इत्यनेन गतिसंज्ञा विहिता. अतः गतिसंज्ञकस्य पुरस् इत्यस्य यो विसर्गः वर्तते तस्यैव अनेन सूत्रेण सत्वं भवति. पुरः प्रवेष्टव्याः इत्यत्र पुरुषशब्दात् प्रथमा बहुवचने पुरः इति रूपं निष्पन्नं. तत्रापि विसर्गस्य सत्वेपि तत्र पुरस् इत्यस्य अगतित्वात् तस्य विसर्गस्य सत्वं न भवति इत्यवधेयम्. तत्र नमःशब्दस्य गतिसंज्ञा विषये कश्चन विचारः कृतः. तदुच्यते ननु च्यर्धवचनं कर्तव्यम् इति वार्तिकसहकारेण च्यर्धवाचिनामेव साक्षात् प्रभृतीनि च इति सूत्रेण गतिसंज्ञा विधानात्. नमस्करोति इत्यत्र नमःशब्दस्य च्यर्धवृत्तित्वाभावात् साक्षात् प्रभृतित्वात् क्रियो योगे गतिसंज्ञा इति मूलोक्तम् असंगतम् इति आक्षेपः. तत्र च्यर्धवचनं नाम अभूत तद्भावे च्विः इत्युक्तत्वात् अभूत तद्भावार्धे यत्र वर्तते नमःशब्दः तदानीमेव गतिसंज्ञा साक्षात् प्रभृतीनि च इति सूत्रेण विधीयते. नमस्करोति इत्यत्र च्यर्धवचनस्य नाम च्यर्धस्य अभावात् अत्र नमःशब्दस्य गतिसंज्ञा एव न भवति. एवं तर्हि साक्षात् प्रभृतित्वात् क्रियो योगे गतिसंज्ञा इति मूलोक्तं कथं संगच्छते इति प्रश्नः. अत्र समाधानम् एवमुच्यते. देवेभ्यो नमः देवान् नमस्करोति इति द्विविध प्रयोगदर्शनात्. इतः पूर्वमेव उक्तं प्रयोगशरणं व्याकरणमिति. अतः प्रयोगानुरोधेन व्याख्यानं क्रियते. यत्र आक्षेपः वर्तते तदानीं तस्य समाधानमपि प्रयोगानुरोधेन कर्तुं शक्यते. अत्र एवमेव क्रियते. देवेभ्यो नमः देवान् नमस्करोति इति द्विविध प्रयोगदर्शनात् वाचकः द्योतकश्चेति नमःशब्दः द्विविधः पठितः. तत्र ऊर्यादिषु क्रियायोगे इत्यर्धाधिकारानुगुण्यात् द्योतकस्यैव ग्रहणं. स्वरादिषु च वाचकस्य नाम स्वरादिनिपातमव्ययम् इति स्वरादिषु वाचकः नमःशब्दः पठितः. क्रियायोगे ऊर्यादिषु द्योतकः नमःशब्दः पठितः. तथा च द्योतकनमःशब्दयोगे ऊर्यादित्वात् गतिसंज्ञायां नमस्परसोर्गत्योः इति सूत्रेण सत्वे नमस्करोति इति रूपं भवति. यदा नमःशब्दः स्वार्धमभिधत्ते करोति हि उत्पत्तिञ्च तदा तस्य नमःशब्दस्य वाचकत्वेन
ऊर्यादीति गतित्वाभावेन नमः करोति इति रूपं भवति। एवञ्च नमःशब्दस्य चर्धवाचित्वाभावेपि न क्षतिः। ऊर्यादित्वात् गतित्वेन सत्वघटितं रूपं स्वरादिपठितस्य अगतित्वात् विसर्गघटितश्चेति इष्टसिद्धेः। अन्यसूत्रं तिरसोऽन्यतरस्याम् इति। तिरसः अन्यतरस्याम् इति पदच्छेदः। विसर्जनीयस्य सः इत्यतः विसर्जनीयस्य इत्यनुवर्तते। सोपदादौ इत्यतः सः इत्यनुवर्तते। कुप्वोः कप्पौ च इत्यतः कुप्वोः इत्यनुवर्तते। एवञ्च तिरसः विसर्गस्य सः वा स्यात् कुप्वोः परयोः इति सूत्रार्थः फलति। अत्र उदाहरणं तिरस्कर्ता इति स्थिते सस्य ससजुषोरुः इति ऋत्वे तस्य खरवसानयोर्विसर्जनीयः इत्यनेन विसर्गे अनेन सूत्रेण विकल्पेन सत्वे तिरस्कर्ता इति रूपं। तदभावपक्षे जिह्वामूलीये कुप्वोः कप्पौ च इत्यनेन तिरःकर्ता इति रूपं। तस्यापि वैकल्पिकत्वात् तदभावे विसर्गे तिरःकर्ता इति रूपम्। अत्र अयं विशेषः। अत्र गतिग्रहणं नानुवर्तते। पराभवे तिरस्कारशब्दप्रयोगात् नाम तिरस्कारशब्दः पराभवार्थे प्रसिद्ध्या प्रयुज्यते। अतः अत्र गतिग्रहणं नानुवर्तते। तदनुवृत्तौ तु तिरोऽन्तर्धौ इति अन्तर्धावेव गतिसंज्ञा विधानात् परिभावस्तिरस्क्रिया इति सत्वघटितप्रयोगः असङ्गतः स्यात्। तिरोऽन्तर्धौ इत्यनेन अन्तर्धौ अर्धे एव तिरसः गतिसंज्ञा विधीयते। यद्यत्र गतिग्रहणम् अनुवर्तते अन्तर्जर्धकस्य तिरसः एव गतित्वात् तस्यैव स्वीकारः कर्तव्यः। तथा स्वीकारे परिभवार्धे तिरस्क्रिया इति प्रयोगः दृश्यते। तत्र सत्वघटितं रूपं न घटते। अतः गतिग्रहणं नानुवर्तते इत्युच्यते। अन्तर्धौ पराभवे च सत्वमिष्यते इति गतिग्रहणं नानुवर्तते। इति गतिग्रहणम् अनुवर्तते अन्तर्ध्यर्धकस्यैव तिरसः विसर्गस्य सत्वं सिद्ध्यति तस्यैव गतित्वात्। गतिसंज्ञाभावकस्य परिभवार्धकस्य तिरस्करया इत्यत्र विद्यमानस्य तिरसः विसर्गस्य सत्वं न सिद्ध्यति। अतः गतिग्रहणमत्र नानुवर्तते इत्युक्तम्। अनन्तरं सूत्रम् अतः कृकमिकंस कुम्भपात्र कुशाकर्णीष्वनव्ययस्य इति। अतः कृकमिकंस कुम्भपात्र कुशाकर्णीषु अनव्ययस्य इति पदच्छेदः। अतः इति पंचमी तेन तस्मादित्युत्तरस्य इति परिभाषया परस्येति लभ्यते। विसर्जनीयस्य सः नित्यं समासे अनुत्तरपदस्थस्य इति सूत्रद्वयम् अत्र अनुवर्तते। समासाक्षिप्त उत्तरपदस्य विशेष्यत्वात् कृशब्देन तदादिग्रहणम् एवञ्च अकारादुत्तरस्य अनुत्तरपदस्थस्य अनव्ययस्य विसर्जनीयस्य समासे नित्यं सः स्यात् करोत्यादिषु उत्तरपदेषु परतः इति सूत्रार्थः फलति। अत्र उदाहरणम् अयस्कारः अयः करोति इत्यर्थे अयशब्दे उपपदे कृधातोः कर्मण्यणि अयस्कार इति स्थिते उपपदसमासे
अत्र विद्यमानस्य अयस्शब्दगतस्य सकारस्य ससजिषोरुः इत्यनेन ऋत्वे तस्य खरवसानयोर्विसर्जनीयः इत्यनेन विसर्गे च कुह्वोः कह्वौ च इति सूत्रं बाधित्वा अनेन सकारादेशे अयस्कारः इति रूपं भवति। एवमेव अयस्कंसः, अयस्कुम्भः, अयस्पात्रम्, अयस्सहिताकुशा, अयस्कुशी, अयस्कर्णी इत्यादीनि उदाहरणानि सिद्धानि भवन्ति। अत्रायं विशेषः अत्र समासाक्षिप्तत्वेन अध्याहृतस्य उत्तरपदस्य विशेष्यत्वं कृकमे इत्यादि सप्तम्यन्तस्य तद्विशेषणत्वात् तदादिविधिः। अत्र च विश्वग्देवयोरद्रियञ्च तावप्रत्यये इति सूत्रे अप्रत्ययग्रहणं ज्ञापकम्। तत्र अप्रत्ययग्रहणेन धातोर्विशेषणत्वे तदादिविधिः ज्ञाप्यते। तथा हि विश्वगञ्चनम् इत्यत्र अद्र्यादेशवारणाय अप्रत्ययग्रहणं कृतम्। अविद्यमानप्रत्ययान्ते अञ्चतौ परे विश्वग्देवयोः सर्वनाम्नश्च अद्र्यादेशः स्यात् इति विश्वग्देवयोरिति सूत्रस्य अर्थः। तदादिविध्यभावे अंचधातूत्तरपदे तदादेशविधानेन विश्वगञ्चनम् इत्यत्र उत्तरपदस्य अंचुधातुरूपत्वाभावेन आदेश अप्रवृत्तौ तद्वारणाय कृतम् अप्रत्ययग्रहणं व्यर्थं सत् धातोर्विशेषणत्वे तदादिविधिं ज्ञापयति। एवं ज्ञापिते च तस्मिन् अंचनमित्यस्य अंचुधात्वादिघटितत्वेन अद्र्यादेशे प्राप्ते तद्वारणाय कृतम् अप्रत्ययग्रहणं स्वांसे चरितार्थम्। अयस्कारः इत्यत्र कारः इति क्रुधात्वादिः भवति। अतः क्रुधात्वादौ परतः अयशब्दसम्बन्धिनः सकारस्य अयशब्दसम्बन्धिनः विसर्गस्य सकारादेशः भवति। अतः इदं तु अन्यत्र फलमिति ज्ञेयम्। ननु अयस्कुम्भी इत्यत्र कुम्भशब्दाभावात् कथं विसर्गस्य सत्वम् इति चेत् उच्यते। अयस्कुम्भी इत्यत्र कुम्भादिरूपस्यैव ग्रहणेन कुम्भी इत्यस्य ग्रहणं न स्यादिति सत्वं न स्यात् इत्याक्षेपे अत्र एवं समाधानम् उच्यते। प्रातिपदिकग्रहणे लिङ्गविशिष्टस्यापि ग्रहणम् इति परिभाषया कुम्भशब्देन स्त्रीलिङ्गविशिष्टस्य कुम्भीशब्दस्यापि ग्रहणात् अयस्कुम्भी इत्यत्र सत्वसिद्धिरिति न कोऽपि दोषः। तलसार्धक्यम् अस्मिन् सूत्रे विद्यमानपदानां सार्धक्यमुच्यते। अतः इति तप्रकरणात् भास्करः इत्यत्र अनेन सूत्रेण सत्वं न भवति, किन्तु कस्कादिषु पाठात् कस्कादिषु च इति सूत्रेण सत्वं सिद्ध्यति। अतः इति अकारग्रहणात् गीःकारः इत्यत्र सत्वं न भवति। तत्र ईकारात् परतः विसर्गस्य सत्वात् सत्वं न भवति। अनव्ययस्य इत्युक्तेः स्वः कामः इत्यत्र न सत्वं। स्वरव्ययम् इत्युक्तत्वात् स्वर्रितव्ययम्। तत्र विद्यमानस्य रेफस्य विसर्गे स्वः कामः इति भवति। अत्र विसर्गस्य अव्ययसम्बन्धित्वात् अनव्ययस्य इत्युक्तेः तादृशविसर्गस्य सत्वं न भवति। समासे इत्युक्तेः यशः करोति इत्यत्र न सत्वं।
अनुत्तरपदस्थस्य इत्युक्तेः परमयशःकारः इत्यत्र सत्वं न भवति। अत्र परमयशःकारः इत्यत्र यशश्शब्दस्य परमञ्च तद् यशश्च परमयशः इति समासे यशश्शब्दस्य उत्तरपदत्वात् तत्र विद्यमानविसर्गस्य उत्तरपदस्थत्वात् तादृशविसर्गस्य सत्वं न भवति। अतः परमयशःकारः इत्येव भवति। अनन्तरं विसर्जनीयस्य विसर्जनीय एव विधीयते कैश्चित् सूत्रैः। तदत्र उच्यते तत्र आदौ शर्परे विसर्जनीयः इति। शर्परे विसर्जनीयः इति पदच्छेदः। विसर्जनीयस्य सः इति सूत्रात् विसर्जनीयस्य इत्यनुवर्तते। शर्परः यस्मात् सः शर्परः तस्मिन् शर्परे इति बहुव्रीहिः। इदं विशेषणं विसर्जनीयस्मरणात् खरीति आक्षिप्यते। अतएवोक्तं विशेष्यश्च अवध्यवधिमतो साजात्यात् विसर्जनीयाक्षिप्तः खरेवा इति। एवञ्च शर्परे खरि विसर्जनीयस्य विसर्जनीय एव स्यात् न त्वन्यत् इति सूत्रार्थः फलति। अत्र उदाहरणं कहात् सरुः। अत्र विसर्जनीयस्य सः इति प्राप्तं सत्वम् एवं घनाघनः क्षोभणः इत्यत्र कुप्वोः कफ्वौ च इत्यनेन प्राप्तं जुह्वामूलीयञ्च बाधित्वा अनेन विसर्गस्य विसर्ग एव भवति। अतएवोक्तं मूले इह यथायथं सत्वं जुह्वामूलीयश्च न इति। तत्र कहात् सरुः इत्यत्र विसर्जनीयस्य सः इत्यनेन सत्वं प्राप्तं। घनाघनः क्षोभणः इत्यत्र कुप्वोः कफ्वौ च इत्यनेन जुह्वामूलीयः प्राप्तः। तदुभयमपि बाधित्वा अनेन विसर्गस्य विसर्ग एव भवति। अतएव यथायथम् इत्युक्तं मूले। अनन्तरं सूत्रं वा शरि। पूर्वसूत्रात् शर्परे विसर्जनीयः इत्यतः विसर्जनीयः इत्यनुवर्तते। विसर्जनीयस्य सः इति सूत्रात् विसर्जनीयस्य इत्यनुवर्तते। एवञ्च शरिपरे विसर्जनीयस्य विसर्जनीय एव वा स्यात् इति सूत्रार्थः। तत्र उदाहरणं हरिष्येते। अत्र हरिः शेते इति स्थिते अनेन सूत्रेण विसर्गस्य विकल्पेन विसर्गादेशे हरिः शेते इति रूपं भवति। पक्षे विसर्गस्य सत्वे तस्य श्चुनाश्चुः इति सूत्रेण श्चुत्वे हरिष्येते इति रूपं भवति। अनन्तरं विसर्गलोपः उच्यते। खर्परे शरिवा विसर्गलोपो वक्तव्यः इति वार्तिकम्। खर् परः यस्मात् सः खर्परः तस्मिन् खर्परे। तथा च खर्परे शरि विसर्गस्य विकल्पेन लोपः भवति इति वार्तिकार्थः। अत्र उदाहरणं रामः स्थाता इति स्थिते अनेन वार्तिकेन विसर्गस्य विकल्पेन लोपे रामस्थाता इति रूपं भवति। तत्र स्थाता इत्यत्र सकारः शिर् थकारः खर्। अतः सकारः खर्परः भवति। अतः खर्परे शरि सकारे परे रामः इत्यत्र विद्यमानस्य विसर्गस्य लोपे रामस्थाता इत्येव रूपं भवति। अस्य वैकल्पिकत्वात् पक्षे वा शरि इति सूत्रेण विसर्गस्य विसर्गादेशे रामः स्थाता इति रूपमपि भवति। तस्यापि वैकल्पिकत्वात्
विसर्गस्य विसर्जनीयस्य सः इति सूत्रेण सत्वे रामस्थाता इति एवं त्रैरूप्यम्। अनन्तरं सूत्रं कुफ्वोः कफ्पौ च। इतः पूर्वमेव एतद् व्याख्यातं। विसर्गस्य जिह्वामूलीय उपध्मानीयौ स्तः कुप्वोः परयोः। कवर्गे पवर्गे च परे विसर्गस्य जिह्वामूलीय उपध्मानीयौ स्तः चाद्विसर्गः इत्युक्तम्। एवं कः करोति अत्र विसर्गस्य कुफ्वोः कफ्पौ च इत्यनेन जिह्वामूलीये कः करोति इति रूपं, विसर्गस्य विसर्ग एव आदेशे कृते कः करोति इति रूपम्। एवमेव कः खनति, कः खनति, कः पचति, कः पचति इत्यादीनि रूपाणि सिद्ध्यन्ति। इदानीं पाठितस्य विषयस्य संग्रहं वदामि। तत्र आदौ सोपदादौ इत्यनेन अपदाद्योः कुफ्योः परयोः विसर्गस्य सत्वं विहितम्। अनन्तरम् अपदादिग्रहणं निवृत्तं। ततः परं नमस्परशोर्गत्योः इत्यादिभिः सूत्रैः विसर्गस्य सत्वं विहितं। तत्र नमःशब्दविषये गतिसंज्ञकः नमःशब्दः कः, आगतिसंज्ञकः कः इति विषये विचारः कृतः। तत्र नमःशब्दः द्योतकः वाचकश्चेति द्विविधः वर्तते। ऊर्यादिषु क्रियायोगे पठितस्य नमःशब्दस्य द्योतकत्वात् तस्य गतिसंज्ञा विद्यते। गतिसंज्ञकस्य नमःशब्दस्य यो विसर्गः वर्तते तस्य नमस्पुरुषोर्गत्योः इत्यनेन सत्वं भवति। यदि वाचकस्य नमःशब्दस्य स्वीकारे तस्य आगतित्वात् तत्र विद्यमानस्य विसर्गस्य अनेन सूत्रेण सत्वं न भवति, तदानीं नमः करोति इत्येव रूपं भवति इत्युक्तम्। एवमेव पुरःशब्दविषये तत्र अव्ययसंज्ञकस्य पुरःशब्दस्य विसर्गस्य पुरोव्ययम् इत्यनेन गतिसंज्ञा विधानात् अनेन सूत्रेण सत्वं भवति। यत्तु अनव्ययस्य पुरःशब्दस्य नाम नगरसंज्ञक नाम नगरार्धक पुर्शब्दनिष्पन्नस्य पुरःशब्दस्य यो विसर्गः वर्तते तस्य आगतित्वात् तत्र विद्यमानस्य विसर्गस्य अनेन सूत्रेण सत्वं न भवति इत्युक्तम्। अनन्तरम् अतः कुरुकमिकंसकुम्भपात्रकुशाकर्णीष्वनव्ययस्य इत्यादि सूत्रैः तत्र सत्वं विहितम्। अनन्तरञ्च शर्परे विसर्जनीयः वाशरी इत्यनेन विसर्गस्य विसर्ग एव विहितः। एवं खर्परे शरि विसर्गलोपो वक्तव्यः इत्यनेन रामस्थाता इत्यादौ विसर्गस्य लोपः विहितः। इत्येवं रीत्या अस्मिन् पाठे विसर्गस्य सत्वादेशः, विसर्गस्य विसर्गादेशः, विसर्गस्य लोपश्च पाठितः विस्तृतेन इत्यलम्।